अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्मसंज्ञितः अधिभूतं चरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतान्वर अन्तकाले च मामेव स्वयन्मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्तत्र संशयः यं यं वाप्य स्मरन् भावं तदस्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु माम् अनुस्मरन्ति च मय्यर्पितमनो बुद्धिः मामेवैत्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नाम्यगामिना परमं पुरुषं योग्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनोरणीयान्तमस्मृत्य सर्वस्य धातारमत्यरूपम् आदित्यवर्णं स्वरस्ताद् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगभोगेन चैव ब्रोर्मध्ये प्राणमाविश्य सम्यक् सतं परं पुरुषमुपैदियोग्यं यदक्षरं वेदविदो वदन्ति विशन्त्यस्य वीतरागाः यदित्यन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्त्याधायात्मनः हस्तितो योगधारणा भूमित्येकाक्षरं ब्रह्म व्याहरन्माम् अनुस्मरन् यः प्रयाति च जन्देहम् इत्येतस्य योगिनः।